तस्य तावदेव यावत् न विमोक्षते। तो एवं जीवन मुक्तस्य यद्वा ज्ञानी जीवस्य एवं संभवति, अन्यथा तो न सारमे तत्र जीवे एवं न भवितुमर्हति। दहराकाशस्तु स्वाभाविक अतिरोहित तत्तद कल्याण गुण इति न बद्धो मुक्तो वा दहराकाशः। तत् जीवः परम ज्योतिरूपसंध्या संपद्य स्वेन ज्योतिः रूपेण अभिसंपद्यते इति संप्रसादः अस्मात् शरीरात् व्युत्थाय। संप्रसादस्य संप्रसादः अपि अत्र सुषुप्ति एव न भवति। संप्रसादः आविर्भूत स्वरूप आविर्भूत अपहत पापत्वादिको अत्र प्रतिपाद्यते, न संसारी। दहराकाशस्तु स्वाभाविक अतिरोहित तत्तद कल्याण गुणा इति बद्धो मुक्तो वा अत्र न बद्धो मुक्तो वा अत्र दहराकाशः। तो बंध मोक्ष कल्पना दहराकाशे न विद्यते। दहराकाशे नित्य मुक्तः एव तत्र मुक्तः सति बंधे बंधने मोक्षः भवति। दहराकाशे उभयोरप्यभावात् बंध मोक्षो न विद्येते नित्य मुक्तस्य चात्मनः इत्यादिवत् बंध मोक्षयोरेव दहराकाशे संभवः नास्ति। अतएव अन्यार्थश्च परामर्शः। मम ध्वनि तत्र सम्यक् श्रूयते सर्वेभ्यः? कथं भगवन्? एवम् आचार्य, सम्यक् श्रूयते। अस्मात् शरीरात् समुत्थाय परम ज्योतिरूपसंध्य संपदीय स्वेन रूपेण अभिनिष्पद्यते इति जीवस्य दहराकाश शब्द निर्दिष्टेन परवस्तुना संपद्य स्वरूपाविर्भावो अभिधीयते। तत्र अस्मात् शरीरात् समुत्थाय इत्यनेन देहपातात् ऊर्ध्वं ज्योतिः अस्मात् शरीरात् संप्रसादः से उत्थानं भवति और क्वचित् लोकान्तरे गत्वा परम ज्योतिषा संपद्यते इति नहीं। तर्येव पुरा एव अहरः ब्रह्म गच्छति, ब्रह्मलोकं गच्छति, किन्तु तत्र गच्छन्नपि न विन्दते अनृतेन प्रत्यूढाः। स्वेन रूपेण अभिनिष्पद्यते जीवस्य दहराकाश शब्द निर्दिष्टेन परवस्तुना संपद्य स्वरूपाविर्भावो अभिधीयते। अत्र व्युत्थानम् अस्मात् शरीरात् समुत्थाय व्युत्थानं स्वरूपाविर्भाव एव वर्तते। तत्र तादृक महात्म्य प्रतिपादनार्थो जीव परामर्श अतो न विरोधः। केचित्सु जीवानां केषाञ्चित् मते ज्ञानी जीवस्यापि एवमेव भवति। ज्ञानी जीवो ब्रह्मनाड्या रात्रौ वप्यर्कमाविशेत्। ज्ञानी जीवः उत्क्रांति ज्ञानी जीवस्य उत्कर्षणं केषाञ्चित् मते न तत् तस्य तावदेव चिरम् इहैव तस्य प्रविलीयन्ते प्राणाः। एवं सद्यः मुक्तिपक्षे तस्य क्वचित् लोकेतरगमनम् इत्यादिकं न भवति। किन्तु ज्ञानीजीव विषये रात्रौ अपि स एव जीवः यदि कृतोपास्तिः पुरा यदानीम् उपासीनः आसीत् तेन उपासना बलेन स तु ब्रह्मनाड्याः ब्रह्मलोकं प्राप्नोति। ब्रह्मलोकं प्राप्य तदनन्तरं स मुच्यते नाम तत्र केवल ब्रह्मलोकादीनां ब्रह्मलोक प्राप्तिः तत्र लोक प्राप्तेः पूर्वमेव मुक्तः। तथापि तस्य ब्रह्मलोकादिगमनम् आप्रायणात् उपासना इत्यादि नियमान् अनुसृत्य यह यावदायुः उपासकः और कृतोपास्ति वेदांती इदानीं तेषां कृतोपास्ति वेदांती आसीत् तादृशः जीवः तस्य जीवस्य अत्र उल्लेखः वर्तते। परम ज्योतिरूपसंध्या उपसंपद्य पश्चात् आविर्भूत स्वरूपस्य आविर्भूत तस्य अपहत पापमत्वादिको अत्र प्रतिपाद्यते। संसारित्वं ज्ञानी जीवस्य संसारित्वं न प्रतिपाद्यते। तेनैव एवं ज्ञायते ज्ञानी जीवेनैव एवं ज्ञायते यत् किमहं साधु अकरवं किमहम साधु करवं नैनं कृता कृते तपतः मुखान्नीलं न वेति चक्रुः। सब सर्व पापमना और भंग्या पुण्येन अपि मुक्तः सन्
आत्मानं स्वदहराकाशे अवतिष्ठति, परमाकाशं प्राप्नोति। तो तस्य विषये बन्धमोक्षादिकल्पना केवलं लौकिकानां दृष्ट्या भवति। तो एवं विधः जीवः अत्र अभिप्रेतः। तो इतर परामर्शः तादृशं जीवम् उद्दिश्य प्रोक्तं भगवता बादरायणे। अन्यार्थश्च परामर्शः। तो चकारेण अन्येषामपि जीवानाम् एवं विधः परामर्शः कथं न भवति तत्र व्याख्यायते। अस्मात् शरीरात् समुत्थाय परम ज्योतिरुपसंपद्य स्वेन रूपेण विनिष्पद्यते इति जीवस्य दहराकाश शब्द निर्दिष्टेन परवस्तुना संपद्य। तत्र लोकेतर गमनं तस्यापि जीवस्य न भवति। संपद्य स्वरूपाविर्भावो अभिधीयते। तत्र ये यथा भागवते परिसर पद्धतिं हृदयमारुणयोदहरम्। तत्रापि दहराकाशम् उद्दिश्य एव वेदस्तुतिः तत् श्रुतिः भगवन्तम् एवं ज्ञापयति। हृदयमारुणयोद तत उदगादनन्त तव धाम शिरः परमम्। ज्ञानीजीवः सन्नपि सः ततः ब्रह्मनाड्या अर्कम् अर्थात् सूर्यमण्डलं भित्त्वा ब्रह्मलोकं प्राप्नोति। तद्भवति केवलम् उपासना संवेगेनैव। स एव जीवः पूर्वमेव मुक्तः सन् तदानीं मुक्त एव भवति। अज्ञानी जीवस्यापि यः केवलम् उपासकः किन्तु येन स्वात्मा भेदेन नाभ्युपगतं तस्यापि ब्रह्मलोकगतिः सूर्यमण्डलं भित्त्वा यथा परिव्राड योगयुक्तात्मा रणे अभिमुखो हतः। उभयोरपि सूर्यमण्डलं भित्त्वा ब्रह्मलोके गतिर्भवति। किन्तु परिव्राड योगयुक्तात्मा ज्ञानीभूतः शास्त्रादिभ्यः आत्मनः स्वरूपं विज्ञाय श्रवणं मननं निधिध्यासन साक्षात्कारादिभिः आत्मानं ज्ञात्वा सुषुम्ना नाड्या स तु ब्रह्मलोकं प्राप्नोति। तो तस्य उत्क्रमणं तस्य भवति ज्योतिषा संपत्तिः। तत् भवति केवलं तस्य औपचारिकं भवति। तो यदा अविज्ञाय रणे चाभिमुखो हतः क्षत्रियः द्विजः यदि रणे चाभिमुखः धर्मयुद्धे यदि म्रियते स च सूर्यमण्डलं भित्त्वा मोक्षं प्राप्नोति। किन्तु तत्र ज्ञानं नास्ति। अज्ञानवशात् अपि स तु विमुच्यते। तो एवम् उभयोः उत्क्रमणे कश्चित् भेदः विद्यते। अस्मात् शरीरात् समुत्थाय परं ज्योतिरुपसंपद्य तेन स्वेन रूपेण विनिष्पद्यते इति जीवस्य दहराकाश शब्द निर्दिष्टेन परम वस्तुना संपद्य स्वरूपाविर्भावो विधीयते। तत्र तादृक् तन्माहात्म्य प्रतिपादनार्थो जीव परामर्श। अन्यार्थश्च परामर्शः। परामर्श जीव परामर्श भूताकाशवार्ता तु निराकृताः। किन्तु जीव विषये अन्य जीव विषये ज्ञानी जीव व्यतिरिक्त जीव विषयेपि एवं प्रोक्तम् इति चेत् तत्र परवस्तुना संपद्य स्वरूपाविर्भावो अभिधीयते। अत्र तातिक महात्म्य प्रतिपादनार्थो जीव परामर्श। अतो न विरोधः। स्पष्टं भवति भवि भट्टजी? अल्पश्रुतेः इति चेत् तदुक्तम्। तो अल्पश्रुतिः अल्पस्थान आश्रयात् अल्पस्वरूप प्रतीतेः न परोयम् इति शङ्कायाः पूर्वमुक्तम् एव उत्तरं व्योमवच्च। तव्योमे पुरा प्रोक्तं दहराकाशे तत्र बद्धमुक्त व्यवस्था न भवति। और दहराकाशस्य सर्वेषामेव आकाशानां व्यापकत्वात् तत्र न्यूनातिरेकः तत्र न भवति। अल्पश्रुतिः अत्र केनचित् अल्पस्थान आश्रयत्वात् अर्भकौकत्वात् इत्यस्य सूत्रे सर्वेषां मनुष्याणां मुष्टिपरिमिते हृदये तदवच्छिन्ने आकाशे संपूर्ण समावेशितं यदि हास्ति इत्यादि वचोभिः यत्किमपि ब्रह्माण्डजाते वर्तते तत्सर्वं मुष्टिमात्र परिमिते शरीरे प्रति व्यक्ति मुष्टिपरिमिते शरीरे शरीराभ्यन्तरगते आकाशे तत्सर्वं कथं भवितुमर्हति? अल्पस्थानाश्रयत्वात् अल्पश्रुतेर् इति चेत् तदुक्तम्। अल्पश्रुतेः इति स्यात्
अल्पस्थानाश्रयत्वात् अल्परूपप्रतीतेः न परोऽयम् अर्थात परः यपः पापमत्वादि व्यतिरिक्तः परः जीवः तन्न भवति इति शङ्कायाः पूर्वम् उक्तम् एव उत्तरं व्योमवत् च। व्योमवत् च यथा आकाशवत् व्योमवत् च इति पूर्वम् उक्तम् एव उत्तरं। पूर्वं यत् प्रोक्तं स्वरूपाविर्भावो अविधीयते जीवस्य दहराकाश शब्द निर्दिष्टेन परवस्तुना संपद्य स्वरूपाविर्भावो अविधीयते। तत्र तादृक् तन्महात्म्यं प्रतिपादनार्थो जीव परामर्शः अतो न विरोधः। च किंचित उभयोः सूत्रयोः शिवार्गमणि दीपिका अनुकृतेः तस्य च ये त्रयाणां सूत्राणाम् एक तत्र अन्योन्य संबंधात् येषां शिवार्गमणि दीपिकाकारेण अप्पय्य दीक्षितेन एवमेव अर्थः विहितम्। प्रतिज्ञावाक्य मध्ये येष संप्रसादो अस्मात् शरीरात् समुत्थाय इत्यादिना अपदपापमत्वादि रूप आविर्भाव उक्तम् इत्याशंक्य आह। दहराकाशस्तु दहराकाशगत सत्यकामत्वस्य मलावृतान् मलावृतान् अस्मान् प्रति तिरोहितत्वम् उच्यते न तु साश्रयं प्रति। अस्मा मलावृतानां प्रति तत्र सत्यकामत्वादीनां तत्र सत्यकामत्वादीनां जीवस्य अपहतपाप्मा सत्यकामः सत्यसङ्कल्पः तद् केवलं संप्रसादात् शरीरात् उत्थाय तत्र स्वेन रूपेण अभिसंपत्तेः अनन्तरं भवति, पूर्वं न आसीत् इति नास्ति नियमः। किन्तु सत्यसङ्कल्पत्वादीनां अज्ञानी जीव तत्र परिचिन्न जीव दृष्ट्या मलावृतत्वं मलावृतत्वात् मलावृतान् अस्मान् प्रति लौकिकान् प्रति तिरोहितत्वम् उच्यते न तु साश्रयं प्रति। आश्रये परमाकाशे अबधपापत्वादीनां तु स्वरसतोपि तत्र भवत्येव अबधपापत्वादीनां तत्र स्वरसतोपि स्थितिर्वर्तते। तस्मात् आविर्भाव साधनापेक्ष कल्पना गौरव परिहाराय नित्य आविर्भूत सकल कल्याण गुण येव दहराकाशः प्रतिपाद्य इति प्रतिपाद्य अभ्युपगन्तव्यम् इति भावः। आविर्भाव साधनापेक्ष कल्पना गौरव परिहाराय ये स्पष्टं भवति। आविर्भाव साधना अपेक्ष कल्पना गौरव परिहाराय आविर्भावः भवति, तस्य साधना तत्कृते आविर्भावस्य कृते साधना भवति, तस्य साधनायाः अपेक्षत्वं भवति अबधपापमत्वादीनां लाभाय इति कल्पना गौरव परिहाराय नित्याविर्भूत सकल कल्याण गुण येव दहराकाशः प्रतिपाद्यः इत्यभिवदन्तव्यम् इति भावः। यदि दहराकाशो न जीवः किमर्थस्तर्हि स एष संप्रसादः इत्यादौ जीवपरामर्शः। एष संप्रसादः इति जीवपर्यायः प्रायशः सर्वेभ्यः स्वीकृतं। तु तत् जीवपरामर्शः कथं तो उच्यते अन्यार्थश्च परामर्शः। यद्यपि जीवपरामर्शः साधु तथापि अहरहर वा एवं विद स्वर्गं लोकमेति प्रकृतो विद्वान् य एष संप्रसादः इति परामृश्यते। तो यह जीवः अहरः ब्रह्मलोकं गच्छन् तं न विन्दति, ते भवन्ति लौकिका जीवाः। तो यह श्रवणमननिध्यासन साक्षात्कार परम्परातः स्वात्मानम् अभ्युपगतवान् स प्रकृतो विद्वान् स एष संप्रसाद इति परामृश्यते। स विद्वान् कदा स्वर्गं लोकं स्वर्गलोकम् इति तस्य स्वर्गलोक प्राप्तो किं भवति इत्याकाङ्क्षितार्थ प्रतिपादकतया अनंतर ग्रंथावतारण औचित्यात्। अत्र स्वर्गलोक इत्यनेन ये अमरपुरी स्वर्ग इंद्रादिभि अधिष्ठितः स्वर्गलोकः अत्र न भवति। अहरः स्वर्गच्छति स्वम् अपीतो भवति। एवं आत्मन्यवस्थितिरेव स्वर्गलोकः। प्रकृतो विद्वान्
येष संप्रसाद इति परामृश्यते स विद्वान्। अच्छा, तदनन्तरं ग्रन्थावतरण औचित्यात्। तदनन्तरं ग्रन्थस्य अवतरणं भवति। यदि पूर्वं अनृतेन इव प्रत्युढाहर ब्रह्मलोकं गच्छन् तं न विन्दति, तो तदनन्तरं भवति अनृतेन इव हि प्रत्युढाः तो अनृतम् एव पुरा यद् निवृत्त मलावरण ये मलावृतान् अस्मान् प्रतितिरोहितत्वम्। तो एवं मलावृतानां प्रतितिरोहितत्वं भवति। तेन अनृतेन प्रत्युढाः सन्तः ते स्वरलोकं ब्रह्मलोकं न गच्छन्ति। और ये अत्र अस्मिन् प्रसंगे दीक्षया क्षपितमलः और क्षपित पशुपाशबन्धाः स्वं संप्राप्य ते ज्ञानी जीवः जीवशिवः अपि यत्र परामृश्यते। अन्यार्थश्च परामर्शः अहरहर वा एवं विद् स्वर्गं लोकमेति इति प्रकृतो विद्वान् य य एष संप्रसादः इति परामृश्यते। य एष संप्रसादः इति पदेन कः जीवः प्रकृतः विद्वान् अत्र विवक्षितम्। स विद्वान् कदा स्वर्गं लोकमेति तस्य स्वर्गलोकं मा प्राप्तो किं भवति इत्याकाङ्क्षितार्थ प्रतिपादकतया अनन्तर ग्रन्थावतरण औचित्यात्। नो चेत् ग्रन्थावतरणस्य का आवश्यकता? यदि स्वर्गलोकं गच्छति तो तर्हि सर्वो जनाः प्रसुप्त एव मुक्ताः स्युः। तो तदनन्तरं ग्रन्थावतरण औचित्यात्। परं ज्योतिः इति निर्दिष्टो दहराकाशः। परं ज्योति इति पदेन अपि दहराकाश एव निर्दिष्टः। मुक्त प्राप्यत्व लिंगात् ब्रह्म इत्येष मुक्त प्राप्यत्व लिंगः परम दहराकाश परम ज्योतिष। प्रोक्तम उपरि परेण ज्योतिषा अभिसंपद्यते। तो परम ज्योतिरेव आकाशः दहराकाशः तत्तु मुक्त प्राप्यत्व लिंगम। कथं परमाकाशः? मुक्तेन मुक्तः मुक्तेन यत् प्राप्यते तद्भवति मुक्त प्राप्यत्व लिंगात् ब्रह्म इति एष। ब्रह्म इति येष आत्मा अपहत पाप्मत्वादि अपहत पाप्मा सत्यकामः सत्यसंकल्पः इत्यादिभिः स एव परम अतः परम ज्योति निर्दिष्टो दहराकाशो मुक्त प्राप्यत्व लिंगात् ब्रह्म इत्येष आत्मा इति होवाच। एतदमृतमभयम् एतद्ब्रह्मेति वाक्यस्य यत् शब्द निर्दिष्टम् अपि जीवं विहाय ज्योति शब्द निर्दिष्ट दहराकाश परत्वेन वक्तुं युक्तम्। शोभनम क्यों जी भट्ट जी? जी स्वामी शरणम। किंचित किंचित आयाति सर्वं नहीं। किंचित अपि न आयाति स्वामी शरणम। बहु क्लिष्टम्। क्लिष्टं सूत्रं मनसि संस्थाप्य शिवार्कम् एतस्य श्रीकण्ठभाष्यं भाष्यपङ्क्तिः यदानीम् उपस्थिता तर्हि एव शिवार्कमणिदीपिका सम्यक् लगति। अथवा तत्र अथवा मुक्तौ निष्पत्तव्य जीवरूप वर्णन परतया तज्जीव परमेवास्तु। यत्र जीव भावः जीव शिव परमशिवयोः उपाधि भेदे विगलिते तज्जीवः परमेवास्तु। अस्मिन् पक्षे यदि अत्र द्वितीया युक्तिः दीयते ज्योतिः शब्देन दहराकाश तत्र मुक्त प्राप्य लिंगात् ब्रह्म एव। तो इदानीम् एवं विधा विसंगतिः अस्य समीचीनं वर्तते। मुक्त प्राप्य तत्र नित्य मुक्तत्व पक्षे यथा वैदिकानां पक्षे ब्रह्म सन् ब्रह्माप्येति एवं शिवः सन् शिवाप्येति। दहराकाशान्तरवर्ती चिदम्बरान्तरवर्ती शिवः सन्नेव शिवत्वं प्राप्नोति इति स्थितौ जीवं विहाय तत्र अथवा मुक्तौ अभिनिष्पत्तव्य
जीवरूपवर्णनपरतया तज्जीव परम् एवास्तु। तत्र जीव केवलं शिष्यबुद्ध्यादौ अवताराय आदौ जीवभावं परिकल्प्य तदनन्तरं स तु जीवः मुक्तजीवः परम एव अस्मिन् पक्षे य एष आत्मा अपहत पाप्मा तद् य इह आत्माम् अननुविद्य व्रजन्ति अथ य आत्मा येष सेतुर्विधृति इत्येतत् प्रकरणगत आत्मशब्दाभ्यां ब्रह्मपरत्वे अपि एतद् वाक्यगत आत्मशब्दस्य जीवपरत्वम् इति वैरूप्यं भवति। तो अस्मिन् पक्षे जीव एव परमात्मा इति जीव एव परमाकाशः अन्यः कश्चित् जीव तत्र ब्रह्मलिंगत्वादि पूर्वकं मुक्त मुक्त जीव मुक्त ब्रह्म मुक्त मुक्त प्राप्यत्वलिंगस्य अत्र प्रसंगः न स्यात् चेत् तो तत्र यदि जीव एव परमः इति पक्षम् आश्रित्य अत्र यदि ऊहा स्यात् तो तस्मिन् किं भवति वैरूप्यं भवति। कथं भवति? ब्रह्मपरत्वे श्रुतिः तु आत्मा इति पदं तत्र प्रयुङ्क्ते। येष आत्मा अपहत पाप्मा तदय इह आत्मा तद् य इहात्मानम् अननुविद्य न अनुविद्य प्रव्रजन्ति इह आत्मानम् अनुविद्य प्रव्रजन्ति अथवा य एष अथय आत्मा स सेतुर्विधृति। तत्र आत्मशब्दस्य असकृत आवृत्तेः आत्मशब्दानां ब्रह्मपरत्वे अपि एतद् वाक्यगत आत्मशब्दस्य जीवपरत्वम् इति वैरूप्यं भवति। तो तत्र तन्निराक्रियते। यदि आत्मशब्द जीवपरः तर्हि एव पूर्वपक्षः यद् प्रथमे विकल्पे न कापि वैरूप्यं न कापि बाधा न कश्चित् वैरूप्यं वैरूप्यं भवति स तु न दोषः। वैरूप्ये बहुतु नाम वैरूप्यम्। आत्मपदस्य जीवस्य आत्मरूपत्वे न कोऽपि दोषः स्यात् च एकस्य ब्रह्मशब्दवत् इति न्यायः। स्यात् च एकस्य ब्रह्मशब्दवत् इति न्यायः। जीवानां नानात्वे कस्य कस्यापि ब्रह्मभावः स्यात् समेषां युगपदमेव ब्रह्मभावः स्यात् इति तत्र असमञ्जसः। एकस्य मुख्य एक जीवस्य ब्रह्मभावः स्यात् स एव एक मुख्य जीवः आत्मा इति पदेन निर्दिष्टः स्यात् चेत् न कोऽपि दोषः। एवं स्थिते स एष सम्प्रसाद इति इत्यादि वाक्यं जीवपरामर्शकम् अपि ज्योतिः शब्दोक्त दहराकाशस्य परब्रह्मणो तत् भावयित्रित्व रूप महिम विशेष प्रतिपादनार्थम न ब्रह्म प्रकरणे जीव परामर्शस्य वैयर्थ्यम इति भावः। द्वितीय विकल्पे कोऽपि दोषः नास्ति। प्रथम विकल्पः आसीत् मुक्त प्राप्यत्वलिंगात् ब्रह्म इत्येष लिंगात् ब्रह्म एव परं ज्योतिः। आत्मा इति होवाच एतदमृतम् एतदभयम् एतद्ब्रह्म इति वाक्येन ये वस्तुतः त्रिस्रो मात्रा मृत्युमत्या प्रयुक्ता। एतदमृतम् एतदभयम् एतद्ब्रह्म तो अत्रापि स आत्मा तत्र जीवस्थाने आत्मा इति पदे इति प्रयुक्तं स्यात् चेत् न कापि बाधा। द्वितीये विकल्पे कश्चित् दोषः न भवति। यतोहि स्यात् च एकस्य ब्रह्म शब्दवत् स्यात् चैकस्य यस्य विच्छेदः कथं स्यात् रामचंद्र शर्मा महाभागा? स्यात् चैकस्य ब्रह्म ब्रह्म शब्दवत् इति न्यायात्। तो जीवपरत्वं मुख्य एक जीवस्य ब्रह्म शब्दवत्। तत्र मुख्य एक जीवस्य एव अत्र प्रसंगः स्यात् चेत् तस्यैव ब्रह्मवत् इति तस्यैव ब्रह्मभावः इति स्यात् चेत् तत्र जीवपरत्वे सति अपि वैरूप्यं न भवति। एवं मुख्य जीवे ब्रह्मत्वं तत्र धारयितुं शक्यते सार्वात्म्यात्। वेदांत प्रक्रियासु अन्येषां चिदाभासत्वं जीवाभासत्वम् एव स्वीक्रियते। सत्यम् आचार्य। परब्रह्मणोः अच्छा जातं न ब्रह्म प्रकरणे जीव परामर्शस्य वैयर्थ्यम् इति भावः। अल्पश्रुतेरिति चेत् तदुक्तम्।
अल्पश्रुतिः शरीराधिकरणे केवलम् अल्पौकस्त्वेन अर्भकौकत्वात् अस्यैव सूत्रस्य मन्ये यत्र आवृत्तिः वर्तते अर्भकौकत्वात् अर्भकत्वम् अल्पे अर्थे वर्तते एवम् एवम् आचार्य। केवलम् अल्पौकस्त्वेन घटाकारादि अवच्छेदेन व्योम्नैव व्यापकत्वं न हीयत इति उक्तम्। अत्र अवच्छेदवादप्रज्ञ घटाकाश मठाकाश इत्यादि आकाशानां तत्तद् घटमठादि व्यवच्छेदकत्वे सति अपि अवच्छेदकत्वे सति अपि आकाशस्य व्यापकत्वेन कापि बाधा। इह तु पुण्डरीकदहरत्वोक्त्या तदवच्छेदक दहरत्वस्यार्थसिद्धत्वे अपि आहत्य दहरत्वोक्त्वा यावान् वा अयमाकाशः इत्यादि सौक्ष्म्य दृढीकरणेन चाल्पत्वं स्वाभाविकम् अवधृतं यद्यपि शरीराधिकरण विषय वाक्येऽपि अणोरणीयान् इत्याह अणीयस्त्वं मुक्तं तथापि महतो महीयान् इति तत्रापि महत्त्वं वर्ण्यते। अत्र ईयसुन् इति प्रत्ययस्य एकस्मिन् सूत्रे महता विस्तरेण तत्र शास्त्रार्थः प्रवृत्तम्। नैयायिकरीत्या तु अणोरणीयान् महतो महीयान् एकस्मिन् एव अधिकरणे भवितुं शक्नुवन्ति सम्भवति किम्? सूक्ष्मत्वे एकत्र लाक्षणिकत्वम् आवश्यकम् आचार्य। एकस्मिन् अधिकरणे विरुद्धधर्मत्वं नैयायिकैः अङ्गीक्रियते। अतः सूक्ष्मत्वे एकत्र अणीयत्वं नाम सूक्ष्मत्वं, महीयत्वं व्यापकत्वं विभुत्वम्। अत्र ईयसुन् इति प्रत्ययेन वैयाकरणरीत्या तु सुसङ्गतम्। अतो अत्र स्वाभाविक अल्पत्ववचनेन व्यापकत्वं हीयत एव इति दहराकाशस्य जीवत्वम् एव युक्तं न तु परमेश्वरत्वं तत्शक्तित्वं च इति अधिकशङ्कापरिहारार्थं सूत्रम्। तत्र न्यूनातिरेक व्यावर्तनाय आहत्य महत्व अनुक्ताौ अपि ब्रह्मश्रुति अपहतपापत्वादि बहुप्रमाणानुरोधात् अल्पत्वं स्थानोपाधिकम्। आहत्यवचनं सूक्ष्मत्वदृढीकरणं च तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् इति शाखान्तरश्रुतं हृदयावच्छेदोपाधिकत्वं विभावयितुम्। इत्यपि सुशिरं सूक्ष्मम् इति उक्ते तस्मिन् तस्य अणीयस्त्वं सूच्यते। तस्मिन् सर्वं प्रतिष्ठितम् इति वचनात् तस्य महतो महीयान् इति लक्षणं भवति। तो तत्र अन्यथा कृष्णहृदयाकाशावच्छेदे समनन्तराधिकरणे वक्ष्यमाणरीत्या अंगुष्ठपरिमाणत्वं स्यात् इत्येतद् अभिप्रायम् उपपादनीयम्। अंगुष्ठपरिमाणत्वे तु तत्र हृदयाकाशेऽपि तत्र भवति बहु ततोपि न्यूनं भवति। न हीयत इति परिहारा व्योमवत् स्वाभाविकं व्यापकत्वम् इहापि न हीयते। अंगुष्ठमात्र परिमाणत्वे सति अपि व्योमस्य सर्वव्यापकत्वात् अंगुष्ठमात्राकाशे परिमितम् अवच्छिन्नस्य आकाशस्य दहरान्तरवर्ती आकाशात् और दहरान्तरवर्ती आकाशस्य सर्वव्यापकात् आकाशात् न कोऽपि भेदः तत्र हृदयावच्छेदो उपाधिकम् अविभावयितुं शक्यते। अन्यथा कृष्णहृदयाकाशवच्छेदे समनन्तराधिकरणे वक्ष्यमाणरीत्या अंगुष्ठपरिमाणत्वं स्यात् इत्येतदभिप्रायम् उपपादनीयम्। तथा च व्योमवत् स्वाभाविकं व्यापकम् इहापि न हीयते। अत्र व्योमवत् इति व्यापकत्व विषये दृष्टान्तः वर्तते। व्योमवद् व्याप्तदेहाय दक्षिणामूर्तये नमः। व्योम एव नहि। एवम् आचार्य, सादृश्यम् अस्ति, तादात्म्यं नास्ति। अन्यथा कृष्णहृदयाकाशावच्छेदे समनन्तराधिकरणे वक्ष्यमाणरीत्या च जातुं परिहाराभिप्रायः जीव पूर्वपक्ष निराकरणे हेत्वन्तरम् आह। जीव पूर्वपक्ष निराकरणे जीवस्य तत्र मुक्तजीवस्य तत्र बद्धजीव निराकरणे हेत्वन्तरम् अनुकृतेश्
अनुकृतेः तस्य च। ये अनुकृति अत्र सूत्रान्तरेभ्यः कदाचित् विभ्रमः मा भूत् इति कृत्वा अनुकृतेः तस्य च अनुकृतेरिति बादरायणः इत्यस्मात् ये सर्वदा भिन्नं वर्तते। इतरपरामर्शात् इति सूत्रप्रकृतो जीवः जीवस्तः जीवः तस्य इत्यनेन परामृश्यते। दहर उत्तरेभ्यः इति सूत्रात् दहर शब्दो अनुवृत्तः षष्ठ्यन्ततया विपरिणम्यते। तथा सा कर्मणि षष्ठी तस्य इति कर्तरि षष्ठी। सूत्रात् दहराकाश शब्दो अनुवृत्तः। दहर उत्तरेभ्यः अत्र उत्तरेभ्यः इत्यस्मिन् कर्मणि षष्ठी और तस्य अनुकृतेः एकः भागः सूत्रस्य अस्मिन् कर्मणि षष्ठी और तस्य च तस्य इत्यस्मिन् कर्तरि षष्ठी। न च उभय प्राप्तो कर्मणि इति कर्तृकर्मोभय प्राप्ति मत कृतयोग कर्मण्येव षष्ठी इति नियमनात्। यदि एकस्मिन् एव वाक्ये कर्मणि अपि षष्ठी कर्तरि अपि षष्ठी स्यात् तो प्राप्ति मत कृतयोग कर्मणि एव षष्ठी स्यात् इति नियमः। न कर्मणि एव षष्ठी स्यात् इति नियमः न भवति कर्तरि तृतीयया भाव्यम् इति शङ्कनीयम्। कर्मणि षष्ठी भवति इति नियमे सति कर्तरि तृतीया भाव्यम् इति शङ्का मा भूत्। यतो हि अग्रे वार्तिककारमतम् अत्र उपन्यस्तं वार्तिककृता शेषे विभाषे इति आकार व्यतिरिक्त स्त्री प्रत्यये तस्य नियमस्य विकल्पितत्वात्। तत्र कर्तरि तृतीया भाव्यम् इति नियमस्य इत्यस्य नियमात् अस्य कल्पितत्वं विकल्पितत्वं वैकल्प्येनैव कर्तृतीया विभाव्यम्। शेषे वार्तिककृता शेषे विभाषा इति आकारक इति अकारक व्यतिरिक्त कारक व्यतिरिक्ते शेषे व्यतिरिक्त स्त्री प्रत्यये तस्य नियमस्य विकल्पितत्वात्। अनुकृतेः तस्य च तत्र स्त्री व्यतिरिक्त स्त्री प्रत्यये अस्य नियमस्य विकल्पः भवति। तो अत्र तस्य च इति पुंलिङ्गं वर्तते। अतः एव इतर परामर्शात् अनेन जीव एव अनेन परामृश्यते। शोभनं शर्मा महाभाग अद्य ये रामसलाही महाभागान् प्राप्नुवन्ति। वैयाकरणाः त एव सन्ति। ओ भौजी त्वया व्याकरणम् अधीतं नै किञ्चित् नैव समीकरणम्। अनुकृतेस्तस्य च तस्य जीवस्य दहराकाश शब्द निर्दिष्ट परम ज्योतिरनुकृतिः अवगम्यते। नैनं सेतुमहोरात्रे तरतो न जरा न मृत्युर्न शोको न सुकृतं न दुष्कृतं सर्वे पाप्मानो अतो निवर्तन्ते अपहत पाप्मा हि एष ब्रह्मलोकः। तस्मात् वा ये तं सेतुं तीर्त्वा अन्धः सन्नन्धो भवति विद्धः सन्नभिद्धो भवति उपतापी सन् न उपतापी भवति। तस्मात् वा एतं सेतुं तीर्त्वा अपि नक्तम् अहरेवाभिनिष्पद्यते सकृद्विभातो ह्येष ब्रह्मलोकः। अस्य अर्थः संक्षेपेण किं भवति? तस्य जीवस्य ज्योतिः परम ज्योतिः अनुकृतिरवगम्यते। परम ज्योतिः अग्रे श्रुतिः परम ज्योति विषये एवं वदति। नैनं सेतुम् अहोरात्रे तरते एनं सेतुम् अहोरात्रे तरतो यः अहोरात्रं रात्रिम् अपि तरति दिवापि तरति दिवारात्रि अहोरात्रं यः अनेन सेतुना अर्थात काल परिच्छेदात् यः परम्पारम् अतीतः भवति तस्य जरा न बाधते तस्य मृत्युर्न भवति शोकं न शोचति तस्य सुकृतं दुष्कृतं न भवति सर्वे पाप्मानो अतो निवर्तन्ते।
पुरा यत् प्रोक्तम् एषा सेतुर्विधरणं तेन सेतुना देशकालादि परिच्छेदं तीर्त्वा तदनन्तरं तस्य जरा मृत्यु शोक सुकृतदुष्कृतादिभ्यः स तु पारं भवति परं पारम्येति और पाप्मानो अतो निवर्तन्ते तस्य सर्वेपि पाप्मा निवर्तन्ते अपहत पाप्मा हि एष ब्रह्मलोकः यतो हि ब्रह्मलोके पाप्मना पाप्मनः श्लेषः न भवति तदधिगमे अश्लेष विनाशौ पूर्वापरयोः किं वर्तते पूर्वापरयोरघयोः अघयोः तस्माद्वा सेतुं तीर्त्वा अन्धः सन् अन्धो भवति अन्धः सन् अनन्धो भवति अन्धः सन् तत्र चक्षुरादीनां तत्र गतिर्न भवति इन्द्रियादिभ्यः परत्वात् अनन्धः भवति आत्मज्योतिः तत्र आत्मज्योतिः अस्य भवति आत्म तत् चक्षुषा चाक्षुषं प्रत्यय न भवति चक्षुरादीनाम् अभावे सति अपि स अनन्धः भवति तत्र अन्धः न विद्धः सन् तत्र शरीरादीनाम् अभावात् विद्धः सन् अविद्धो भवति उपतापी सन् न अनुपतापी भवति तस्माद् वा ए सन्नपि अर्थात् वस्तुतः स्वरूपतस्तु तत्र न भवति येषां वेधः अन्धत्व उपतापित्वं किन्तु एषु सत्स्वपि तन्न भवति तस्माद् वा एतं सेतुं तीर्त्वा अपि नक्तम् अहरेव अभिनिष्पद्यते अर्थात दिवा च नक्तं च उभयोः परं पारं याति काल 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 परिघाम् उत्तरति सकृत् विभातो ह्येष ब्रह्मलोकः एकवारं तस्य सकृत् दिवा भवति इति अस्मिन्नेव प्रकरणे अपराविश्रुतिः वर्तते सकृत् दिवा भवति एकवारम् अवगते अज्ञानान्धकारे पुनः तस्य कदानीमपि तत्र ब्रह्मलोक अविद्या तत्कार्ययोः सत्यत्वबुद्धिः तस्य नैव उत्पद्यते अत्र हि दहराकाशं प्राप्तस्य पाप्मकार्यान्धत्वादि अभावे सततोदित प्रकाशत्वे च प्राप्यस्य दहराकाशस्य अबध पाप्मत्वं हेतुना उच्यते अनुकृतेः तस्य च अहत पाप्मत्वादि तस्य तद हेतुत्वं निरञ्जनः परमं साम्यमुपैति क्वचित् निरञ्जनं परमसाम्यमुपैति विद्वान् इत्यपि यस्य पाठान्तरः वर्तते श्रुत्यन्तर प्रसिद्धं तेन दहराकाशं प्राप्तस्य उक्तफलावाप्तिः तत् साम्यापत्तिरूपा तदनुकृतिः उक्तफलं येन प्राप्तं तस्य साम्य आपत्तिरूपा तदनुकृतिः इति लभ्यते सा च तयो भेद एव उपपद्यते अतश्च अयं जीव यतो हि जीव विषये यदि जीव एव अस्य किं संप्रसादः वा और यदि चिदंबरः वा जीव एव स्यात् तो तद्देवं भवितुं नार्हति तेन दहराकाशं प्राप्यस्य उक्तफलावाप्तिः तद साम्यापत्तिरूपा तदनुकृति इति लभ्यते सा च ततो भेद एव उपपद्यते अतश्च अयं जीवः न अयं जीवः इति तात्पर्यम् अपि च स्मर्यते तत्र दहर पुण्डरान्तरवर्ती स्मृत्यादिभ्यः अस्य उपोद्बलकत्वेन अग्रिमे सूत्रे स्मृतयः उदाहर्यन्ते इदानीम् अनुकृते इत्यस्य किवार्गमणि दीपिका विचार्यते इतर परामर्शात् इति सूत्र प्रकृतो जीवस्य इति अनेन परामर्श्यते अनुकृतेः इत्यनेन इतर परामर्शात् अस्य पूर्ववर्ती सूत्रे यत् जीवः राधान्तितम् और जीवः अपि इति राधान्तितम् जीवे सति अपि सिद्धान्ते बाधा नैवायाति इति यदि उपरि प्रतिपादितं तस्य दहर उत्तरेभ्यः इति सूत्रात् दहर शब्दो अनुवृत्तः षष्ठ्यन्ततया विपरिणम्यते सा कर्मणि षष्ठी तस्य कर्तरि षष्ठी तस्य अनुकृतेः तस्य च इति अनुकृतेः इत्यस्मिन् कर्मणि षष्ठी तस्य च इति तस्य इत्यस्मिन् कर्तरि षष्ठी न च उभय प्राप्तो कर्मणि इति कर्तृकर्मोभय प्राप्तिं
प्राप्ति मत कृत योग कर्मणि एव षष्ठी इति नियमनात् कर्तरि तृतीयया भाव्यम् इति शङ्कनीयम्। अत्र कर्तरि कर्तरि अर्थात् अनुकृतेः अस्मिन् तृतीया विभक्तिः स्यात् इति न भावनीयम्। यतोहि अत्र अग्रे वार्तिक कथं न भावनीयं तत्र वार्तिकमतं वार्तिककारमतं अत्र दीयते। शेषे विभाषे तत्र केवलं स्त्री प्रत्यये तस्य नियमस्य विकल्पितत्वात्। यदि एकस्मिन्नेव वाक्ये कर्मणि अपि षष्ठी कर्तरि अपि षष्ठी तो तस्य पूर्वतरे किं तृतीया तृतीया भाव्यम् इति नियमः अत्र न लगति। तत्र स्त्री प्रत्यये सति एव एवं नियमः भवति। ततश्च तेन सूत्रेण अत्र षष्ठी नियम्यते इति कर्तृकर्मणोः कृति अनेन सूत्रेण इति सूत्रे अत एव कर्तरि कर्मणि च षष्ठी कर्तरि अपि षष्ठी कर्मणि अपि षष्ठी अनुकृतेः अनुकारः। इतर परामर्श सूत्रात् न इत्यनुवर्तते। तथा च तस्य जीवस्य दहराकाशानुकृतेश्च हेतोः दहराकाशो न जीवः। अत्र अनुकर्तरि अनुकर्त्यनुकार्यभावस्य भेदगर्भत्वात् इति सूत्रार्थः। अस्मिन्नर्थे सूत्रं योजयति तस्मिन् जीवस्य इत्यादि अनुकारः भवति तथापि तद्वद पञ्चकृत्यानि करोति। माया प्रमाता परमेश्वरवत् यद्वा चित्शक्तिवत् तद्वत् पञ्चकृत्यानि करोति। रक्त्यव भासन रक्ति अवभासन अन्य किमपि बीजावस्थापन विलापनतस्थानि। तो इत्र अनुकृतिः अनुकृतेः तत् तत्र अनुकृतिः भवति अनुकारः। अनुकारी अनुकार्यभावस्य तत्र अनुकार्य एव नास्ति। जीवः अनुकरोति कम् अनुकरोति इति विप्सायाम् अनुकार्यः कः अनुकार्यः इति भेदगर्भत्वात् इति सूत्रार्थः। अस्मिन् अर्धे सूत्रं नियोजयति तस्य जीवस्य इत्यादिना परम ज्योतिः अनुकृतिरिति न चात्र कर्मणि च इति सूत्रेण षष्ठ्याः समासनिषेधशङ्कनीयः। तस्य उभयप्राप्तौ कर्मणि इति सूत्रेण कर्मणि इति शब्दम् उच्चार्य षष्ठी नियमिता आश्चर्यो गवां दोः अशिक्षितेन अगोपालकेन इत्यादौ तद्विषयत्वात्। अत्र षष्ठी शब्दस्य किं भवति आश्चर्यो गवां दोः अशिक्षितेन अगोपालेन इत्यादौ तद्विषयत्वात्। यत्र षष्ठी निषेधः षष्ठी समास निषेधः क्व भवति भयप्राप्तो कर्मणि इति सूत्रेण कर्मणि शब्दम् उच्चार्य षष्ठी नियमिता। अत्र कर्तरि षष्ठी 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 समासः षष्ठ्या समासः समास निषेधः न भवति। कथं तत्केवलम् आश्चर्यो गवां दोः अशिक्षितेन अगोपालकेन अस्मिन् विषये षष्ठी षष्ठी न भवति। षष्ठी नियमिता कर्तृकर्मणो कृति इति सूत्रस्य एव उभयत्रापि षष्ठी युक्तत्वात्। दहराकाशं प्राप्तस्य अनेन तं सेतुं तीर्त्वा इत्यस्य अथ य आत्मा सेतुर्विधृतिः सेतुवत् सेतुवद् असङ्करापादकत्वेन प्राग्वर्णितम् एतं दहराकाशं प्राप्तस्य सेतुं तीर्त्वा अर्थात् प्राग्वर्णितम् एतं दहराकाशं प्राप्तस्य यः दहराकाशं प्राप्तः स एव सेतुं उत्तीर्णवान् इति अत्र दर्शितम्। अन्धत्वादेः इत्यादि शब्दस्य श्रुतौ विद्धोपतापित विद्धः अविद्धः उपतापित अनुपतापित इति शब्दाभ्याम् उक्ता उक्तौ आयुधाधिवेधव्याधि वेधव्य आधि संगृहीतौ। विद्धः सन्न विद्धः अविद्धः इति अनेन आयुधादिभिः विद्धः सन्नपि तस्य स नैव विद्यते। उक्तम् एकः ब्रह्मविद्यायाः श्रीविद्याक्रमे कश्चित् रक्षाकवचं वर्तते। तत्र उक्तं
शस्त्रतस्य पुष्पेण प्रहृतवत् भवति। ये आगमिकेषु ये केचन ब्रह्मविद्यापरत्वाः श्रीविद्यापराः स्तोत्राणि कवचादीनि सन्ति, तेषाम् अपि ते सर्वे उपनिषद ब्रह्मरीत्या एव तेषां प्रवृत्तिर्भवति। तो तत्रापि अस्य सूत्रस्य ज्ञातुः किं भवति, माल्यादीनि सुखदानि भवन्ति वै। सशस्त्रादिभिः प्रहृतः सन् अपि यथा पुष्पेण कश्चित् प्रहृतः स्यात् एवं प्रत्युत सुखावहः भवति। एवमेव विद्धः अविद्धः। यः सेतुं तीर्त्वा स्थितः स विद्धः सन् अपि अविद्धः भवति। शस्त्रघातादिजन्यः वेधः अपि तस्य सुखावहः, अर्थात् स नैव विद्यते। विद्धोपतापी शब्दाभ्याम् उक्तौ आयुधादिवेधव्याधि संगृहीतौ सततोदित प्रकाशत्व अपहत पापमत्वाद शब्दाभ्याम सप्तम्यंत प्रथमांताभ्याम अपि नक्तम अहरेव अभिनिष्पद्यते। सकृत विभातो हि एष ब्रह्मलोकः इति पुनरस्मिन् वाक्ययोरर्थः गृहीतः। सकृत विभातोऽयं ब्रह्मलोकः। अस्य वाक्यस्य अर्थः अस्मिन् प्रथमे किं नैनं सेतुमहोरात्रे तरतो अस्मिन् वेदवाक्ये अस्मिन् उपनिषद मंत्रे तत्सर्वं गृहीतं वर्तते। इस अनुकृतेः इत्यस्य विचारः श्वः पुनः करिष्यामः। अद्य किञ्चित् विलम्बः जातः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम् पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभासने प्रणम्यन्ते स्वामी। आचार्य प्रणम्यन्ते स्वामी चरण। नमो नारायण। नमो नारायण स्वामी। नारायण।